कल्लूरु श्रीमहालक्ष्मीस्तोत्र पाहि पद्मप्रिये देवी पाहि पद्मिनि सर्वदा पाहि पद्मालये लक्ष्मी पाहि पाहि वरप्रदे श्रीलक्ष्मी मोक्षलक्ष्मीश्च जयलक्ष्मी सरस्वती इत्याद्यानेकरूपैर्मां पाहि पाहि वरप्रदे श्रीरूपिणी नमस्तुभ्यं भूरूपिणि सुरेश्वरी दुर्गारूपिणि मां नित्यं पाहि पाहि वरप्रदे हिरण्यालङ्कृते देवी गुणार्णवे हिरण्यगर्भजननी पाहि पाहि वरप्रदे शाण्याश्मनीकृतावासे शरणे विष्णुवल्लभे शरणागतपरिद्रात्री पाहि पाहि वरप्रदे कल्लूरस्तमहालक्ष्मी करवीरनिवासिनी कैवल्यपलदात्रीत्वं पाहि पाहि वरप्रदे वल्लभे लक्ष्मी दैत्यव्यूहविघातिनी सिंहारूढे हरिभक्तं च पाहि पाहि वरप्रदे सर्वज्ञे सर्ववरदे सदा मयिरयां कुरु दत्वा मे हरिभक्तिं च पाहि पाहि परप्रदे इति स्तुत्यष्टकं देव्या यः पटे शृणुयादपि तस्य विघ्नः प्रणश्यन्ति सिद्धन्ति च मनोरथाः इति श्रीकल्लूरुक्षेत्रस्य श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णं सकल अभीष्टन्तः कल्लूरुमहालक्ष्मीस्तोत्रवन् ಕಲಿಯಿರಿ ಮತ್ತು ನಿಮಗೆ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಮತ್ತು ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ಕೊಳೋದನ್ನು ಮರಿಬೇಡಿ ಆ ನಂತರ ಬೆಲ್ ಬಟನ್ ಐಕನ್ನ ಒತ್ತೋದನ್ನು ಮರಿಬೇಡಿ ಧನ್ಯವಾದಗಳು